ॐ श्री गणेशाय नमः। श्री गणेश अष्टोत्तरशतनाम स्तोत्रम्। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः। स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः। योगादिपस्तारकस्थः पुरुषो गजकर्णकः। चित्रांगश्यामदशनो भालचन्द्रश्चतुर्भुजः। शम्भुतेजायज्ञकायः सर्वात्मा साम्यवृङ्मिता। कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः। निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः। इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः। अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः। कामिनी कामिना काम मालिनी केलिलालितः। अमोघ सिद्धिराधारा आधारा देवर्जितः। इन्दीवरदलश्यामा इन्दुमण्डलनिर्मलः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत्। कारुण्यदेहः कपिलो गुह्यागमनिरूपितः। गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः। पूर्णानन्दापरानन्दो धनदो धरणीधरा। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। भव्यो भूतालयो भोग दाता चैव महामनाः। वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः। विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक्। स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः। कीर्तिता सुखहारी च त्रिवर्गफलदायकः। चतुर्बाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः। सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात्। कामरूपः कामगतिर्द्विरदोदीपिरक्षकः। क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः। प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः। भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः। इत्येवं देवदेवस्य गणराजस्य धीमतः। शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं। सहस्रनाम नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं। ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं। पठेत् स्तोत्रमिदं भक्त्या गणराजा प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः। स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः। योगादिपस्तारकस्थः पुरुषो गजकर्णकः। चित्रांगश्यामदशनो भालचन्द्रश्चतुर्भुजः। शम्भुतेजायज्ञकायः सर्वात्मा साम्यवृङ्मिता। कुलाचलांशो व्योमा नाभिकल्प
कल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदो दीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराज प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांसो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावहः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता
कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदो दीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजा प्रसीदति। श्रीगणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधाराधेवर्जितः इन्दीवर्दलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा
तथा सौभाग्यवर्धनः कीर्तितः सुखहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाच्छमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजिकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। श्रीगणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधारा आधारा देवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूद्धरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तितः सुखहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाच्छमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजिकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां
सारभूतं प्रकीर्तितं सहस्रनाम नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगस्यामिदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधारा आधारा देवर्जितः इन्दीवरदलश्यामा इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तितः सुखहारी च त्रिवर्गफलदायकः चतुर्बाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः
चित्राङ्गस्यामिदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजायज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांसो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधारा आधारा देवर्जितः इन्दीवरदलश्यामा इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रव्रत कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाच्छमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजा प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्राङ्गस्यामिदसनो भालचन्द्रश्चतुर्भुजः शम्भुतेजायज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांसो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी
केलिलालितः अमोघसिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाधिष्ठो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजा प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजायज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघसिद्धिराधार आधाराधेयवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाधिष्ठो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग
दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्दुर्दोदीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजा प्रसीदति। श्रीगणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांसो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधारा देवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूद्धरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर्हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्दुर्दोदीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो
दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजिकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधारा आधारा देवर्जितः इन्दीवरदलश्याम इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहः कपिलो गुह्यागमनिरूपितः गुहाशयो गहाभ्यस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तितः सुखहारी च त्रिवर्गफलदायकः चतुर्बाहुश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्दुर्दोदीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजिकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा
विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधारा आधारा देवर्जितः इन्दीवरदलश्यामा इन्दुमण्डलनिर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तितः सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजिकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजः प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः
सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधारा आधारा देवर्जितः इन्दीवरदलश्याम इन्दुमण्डल निर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रव्रत कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाच्छमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजिकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सार्वभूतं प्रकीर्तितं सहस्रनाम नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराज प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्राङ्गश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजायज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधारा आधारा देवर्जितः इन्दीवरदलश्याम इन्दुमण्डल निर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रव्रत कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो
घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्द्विरदोदीपिरक्षकः क्षेत्राधिपाक्षमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनाम नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजा प्रसीदति। श्री गणेशार्पणमस्तु। गणेश्वरो गणक्रीडो महागणपतिस्तथा विश्वकर्ता विश्वमुखो दुर्जयो दुर्जयो जयः स्वरूपः सर्वनेत्राधि वासो वीरासनाश्रयः योगादिपस्तारकस्थः पुरुषो गजकर्णकः चित्रांगश्यामदशनो भालचन्द्रश्चतुर्भुजः शम्भुतेजा यज्ञकायः सर्वात्मा साम्यवृङ्मिता कुलाचलांशो व्योमा नाभिकल्पद्रुमवनालयः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धा कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः इक्षुचापधरः शूली कान्तिकन्दलिताश्रयः अक्षमालाधरो ज्ञान मुद्रावान् विजयावः कामिनी कामिना काम मालिनी केलिलालितः अमोघ सिद्धिराधार आधारा देवर्जितः इन्दीवरदलश्याम इन्दुमण्डल निर्मलः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कमण्डलूधरः कल्पः कपर्दे कटिसूत्रभृत् कारुण्यदेहा कपिलो गुह्यागमनिरूपितः गुहाशयो गहाब्धिस्थो घटकुम्भो घटोदरः पूर्णानन्दापरानन्दो धनदो धरणीधरा बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः भव्यो भूतालयो भोग दाता चैव महामनाः वरेण्यो वामदेवश्च वन्द्यो वज्रनिवारणः विश्वकर्ता विश्वचक्षुर् हवनं हव्यकव्यभुक् स्वतन्त्र सत्यसङ्कल्पस्तथा सौभाग्यवर्धनः कीर्तिता सुखहारी च त्रिवर्गफलदायकः चतुर्वाहश्चतुर्दन्तश्चतुर्थी तिथिसम्भवः सहस्रशीर्षा पुरुषः
सहस्राक्षा सहस्रपात् कामरूपः कामगतिर्दुर्दोदीपिरक्षिकः क्षेत्राधिपाच्छमा भर्ता लयस्थो लड्डुकप्रियः प्रतिवादिमुखस्तम्भो दुष्टचित्तप्रमर्दनः भगवान् भक्तिसुलभो याज्ञिको याजिकप्रियः इत्येवं देवदेवस्य गणराजस्य धीमतः शतमष्टोत्तरं नाम्नां सारभूतं प्रकीर्तितं सहस्रनां नामाकृष्य प्रोक्तं स्तोत्रं मनोहरं ब्राह्ममुहूर्ते चोत्थाय स्मृत्वा देवं गणेश्वरं पठेत् स्तोत्रमिदं भक्त्या गणराजा प्रसीदति। श्री गणेशार्पणमस्तु।